नमस्कार मित्रों, महादेव हर जन्म कुंडली में जयरे नवग्रह देवताओं प्रतिकूल परिस्थिति में चलता होय त्यारे आ ग्रहों ने प्रसन्न करवा माटे एमने अनुकूल परिस्थिति में लावा माटे थई एमनो जे दिव्य अने अद्भुत मंत्र छे जेनो आपणे 21 वक्त पाठ करवा जई रह्या छीए। आ पाठ ने नित्य सवार सांज सांभळवामां आवे तो बधा ज ग्रहो अनुकूल बने छे ने आपणा धारेला कार्यो आपणी मननी इच्छाओ बधी सफळ थाय अने ग्रहो बधा अनुकूल बने एटला माटे थई नित्य आ पाठने सांभळवो जोईए। मां देवहर ओम सूर्यः सूर्यमथेन्दुरुच पदवीम षण्मङ्गलं मङ्गलः सद्बुधिञ्च बुधो गुरुश्च गुरुताम् शुक्रः सुखं शंसनिः राहु बाहुबलं करोतु विपुलं केतुकुलो सुन्नतिं नित्यं प्रीतिकरा भवन्तु सततं सर्वे प्रसन्ना ग्रहाः सूर्यः सूर्यमथेन्दुरुच्च पदवीं षण्मङ्गलं मङ्गलः सद्बुद्धिं च बुधो गुरुश्च गुरुताम् शुक्रः सुखं शंसनिः राहुः बाहुबलं करोतु विपुलं केतुः कुलोन्नतिम् नित्यं प्रीतिकरा भवन्तु सततं सर्वे प्रसन्ना ग्रहा सूर्यः सूर्यमथेन्दुरुच्च पदवीं षण्मङ्गलं मङ्गलः सद्बुद्धिं च बुधो गुरुश्च गुरुतां शुक्रसुखं शंसनिः राहु बाहुबलं करोतु विपुलं केतुकुलस्योन्नतिं नित्यं प्रीतिकरा भवन्तु सततं सर्वे प्रसन्ना ग्रहा सूर्यः सूर्यमथेन्दुरुच्च पदवीं षण्मङ्गलं मङ्गलः सद्बुद्धिं च बुधो गुरुश्च गुरुताम् शुक्रः सुखं शंसनिः राहु बाहुबलं करोतु विपुलं केतुं कुलस्योन्नतिं नित्यं प्रीतिकरा भवन्तु सततं सर्वे प्रसन्ना ग्रहा सूर्यः सूर्यमथेन्दुरुच्च पदवीं षण्मङ्गलं मङ्गलः सद्बुद्धिं च बुधो गुरुश्च गुरुताम् शुक्रः सुखं शंसनिः राहु बाहुबलं करोतु विपुलं केतुः कुलस्योन्नतिं नित्यं प्रीतिकरा भवन्तु सततं सर्वे प्रसन्ना ग्रहा सूर्यः सूर्यमथेन्दुरुच्च पदवीं षण्मङ्गलं मङ्गलः सद्बुद्धिं च बुधो गुरुश्च गुरुताम् शुक्रः सुखं शंसनिः राहु बाहुबलं करोतु विपुलं केतुः कुलस्योन्नतिं नित्यं प्रीतिकरा भवन्तु सततं सर्वे प्रसन्ना ग्रहा सूर्यः सूर्यमथेन्दुरुच्च पदवीं षण्मङ्गलं मङ्गलः सद्बुद्धिं च बुधो गुरुश्च गुरुताम् शुक्रः सुखं शंसनिः राहु बाहुबलं करोतु विपुलं केतुः कुलस्योन्नतिं नित्यं प्रीतिकरा भवन्तु सततं सर्वे प्रसन्ना ग्रहा
सूर्यः सूर्यमतेन्दुरुच्च पदवीं सन्मङ्गलं मङ्गलः सद्बुद्धिं च बुधो गुरुश्च गुरुताम् शुक्रः सुखं शंसनि राहु बाहुबलं करोतु विपुलं केतुं कुलोऽस्योन्नतिम् नित्यं प्रीतिकरा भवन्तु सततं सर्वे प्रसन्ना ग्रहा सूर्यः सूर्यमथेन्दुरुच्च पदवीं सन्मङ्गलं मङ्गलः सद्बुद्धिं च बुधो गुरुश्च गुरुतां शुक्रः सुखं शंसनिः राहु बाहुबलं करोतु विपुलं केतुः कुलोऽस्युन्नतिं नित्यं प्रीतिकरा भवन्तु सततं सर्वे प्रसन्ना ग्रहा सूर्यः सूर्यमतेन्दुरुच्च पदवीं षण्मङ्गलं मङ्गलः सद्बुद्धिं च बुधो गुरुश्च गुरुता शुक्रसुखं शंसनि राहु बाहुबलं करोतु विपुलं केतुः कुलोऽस्युन्नतिं नित्यं प्रीतिकरा भवन्तु सततं सर्वे प्रसन्ना ग्रहा सूर्यः सूर्यमथेन्दुरुच्च पदवीं सन्मङ्गलं मङ्गलः सद्बुद्धिं च बुधो गुरुश्च गुरुदां शुक्रः सुखं शंसनिः राहु बाहुबलं करोतु विपुलं केतु कुलस्योन्नतिं नित्यं प्रीतिकरा भवन्तु सततं सर्वे प्रसन्ना ग्रहा सूर्यः सूर्यमथेन्दुरुच्च पदवीं सन्मङ्गलं मङ्गलः सद्बुद्धिं च बुधो गुरुश्च गुरुतां शुक्रः सुखं शंसनिः राहु बाहुबलं करोतु विपुलं केतु कुलस्योन्नतिं नित्यं प्रीतिकरा भवन्तु सततं सर्वे प्रसन्ना ग्रहा सूर्यः सूर्यमथेन्दुरुच्च पदवीं षण्मङ्गलं मङ्गलः सद्बुद्धिं च बुधो गुरुश्च गुरुदां शुक्रः सुखं शंसनिः राहु बाहुबलं करोतु विपुलं केतु कुलस्योन्नतिं नित्यं प्रीतिकरा भवन्तु सततं सर्वे प्रसन्ना ग्रहा सूर्यः सूर्यमथेन्दुरुच्च पदवीं षण्मङ्गलं मङ्गलः सद्बुद्धिं च बुधो गुरुश्च गुरुतां शुक्रः सुखं शंसनिः राहु बाहुबलं करोतु विपुलं केतु कुलस्योन्नतिं नित्यं प्रीतिकरा भवन्तु सततं सर्वे प्रसन्ना ग्रहा सूर्यः सूर्यमथेन्दुरुच्च पदवीं षण्मङ्गलं मङ्गलः सद्बुद्धिं च बुधो गुरुश्च गुरुतां शुक्रः सुखं शंसनिः राहु बाहुबलं करोतु विपुलं केतु कुलस्योन्नतिं नित्यं प्रीतिकरा भवन्तु सततं सर्वे प्रसन्ना ग्रहा सूर्यः सूर्यमथेन्दुरुच्च पदवीं षण्मङ्गलं मङ्गलः सद्बुद्धिं च बुधो गुरुश्च गुरुतां शुक्रः सुखं शंसनिः राहु बाहुबलं करोतु विपुलं केतुं कुलोऽस्युन्नतिं नित्यं प्रीतिकरा भवन्तु सततं सर्वे प्रसन्ना ग्रहा सूर्यः सूर्यमथेन्दुरुच्च पदवीं षण्मङ्गलं मङ्गलः सद्बुद्धिं च बुधो गुरुश्च गुरुतां शुक्रः सुखं शंसनिः राहु बाहुबलं करोतु विपुलं केतु कुलस्योन्नतिं नित्यं प्रीतिकरा भवन्तु सततं सर्वे प्रसन्ना ग्रहा
सूर्यः सूर्यमथेन्दुरुच्च पदवीं सन्मङ्गलं मङ्गलः सद्बुद्धिं च बुधो गुरुश्च गुरुतां शुक्रः सुखं शंसनिः राहु बाहुबलं करोतु विपुलं केतुकुलोऽस्युन्नतिं नित्यं प्रीतिकरा भवन्तु सततं सर्वे प्रसन्ना ग्रहा सूर्यः सूर्यमथेन्दुरुच्च पदवीं सन्मङ्गलं मङ्गलः सद्बुद्धिं च बुधो गुरुश्च गुरुतां शुक्रः सुखं शंसनिः राहु बाहुबलं करोतु विपुलं केतुः कुलोऽस्युन्नतिं नित्यं प्रीतिकरा भवन्तु सततं सर्वे प्रसन्ना ग्रहा सूर्यः सूर्यमथेन्दुरुच्च पदवीं सन्मङ्गलं मङ्गलः सद्बुद्धिं च बुधो गुरुश्च गुरुतां शुक्रः सुखं शंसनिः राहु बाहुबलं करोतु विपुलं केतुकुलोऽस्युन्नतिं नित्यं प्रीतिकरा भवन्तु सततं सर्वे प्रसन्ना ग्रहा सूर्यः सूर्यमथेन्दुरुच्च पदवीं सन्मङ्गलं मङ्गलः सद्बुद्धिं च बुधो गुरुश्च गुरुतां शुक्रः सुखं शंसनिः राहु बाहुबलं करोतु विपुलं केतुः कुलोऽस्युन्नतिं नित्यं प्रीतिकरा भवन्तु सततं सर्वे प्रसन्ना ग्रहा सर्वे प्रसन्ना ग्रहा ॐ नमः इति।